ఓం సూర్యాయ నమ ఆదిత్య హృదయం ఈ ఆదిత్య హృదయం వాల్మీకి రామాయణంలోని యుద్ధకాండలో ఒక భాగం శ్రీరాముడు సూర్యభగవాను ఉద్దేశించి ఈ స్తోత్ర పారాయణం చేస్తాడు ఈ స్తోత్ర పారాయణం వలన ఆ సూర్యదేవుని అనుగ్రహం కలిగి ఆయురారోగ్యాలు శత్రు వినాశనం మరియు విజయం చేకూరుతుందని భక్తుల ప్రగాఢ విశ్వాసం యుద్ధ పరిశ్రాంతం समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रविद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वा विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान्पातिगभस्तिभिः एष ब्रह्मा च विष्णु च स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमोह्यपां पितरो वसवः साद्याः अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टमार्ताण्डकुंसुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः कोमनादस्तमो भेदी ऋग्यजुःसामपारगः घनवृष्टिरपां मित्रो विन्द्यवीतिप्लवङ्गमः मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् ते, ते नमः पूर्वाय गिरये पश्चिमायादये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्ययादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप् तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजतिः प्रभुः पायत्येष तपत्येष वर्ष्यत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोतॄणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सुकृत्येषु कान्तादेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जग्रामाभ्यागतो यथा एतच्छ्रुत्वा महातेजाह्नष्टशोको भवेत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वात् परं हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथरविर्वदन्निरीक्ष्य रामं मुदितमनः परमं प्रकृष्यमाना निशिचरपतिसंक्षयं विदित्वा सुरगणमद्य गतो वाचस्वरेति